얘네 지가 이 하듯이야 이 아니야? 다 맞다. की जय। नमः तस्यै नमो नमः। ओम या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमः तस्यै नमो नमः। ओम या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमः तस्यै नमो नमः। ओम या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमः तस्यै नमो नमः। ओम या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमः तस्यै नमो नमः। ओम या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमः तस्यै नमो नमः। ओम या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमः तस्यै नमो नमः। ओम या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमः तस्यै नमो नमः। ओम या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमः तस्यै नमो नमः। ओम या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमः तस्यै नमो नमः। ओम या देवी सर्वभूतेषु विषयरूपेण संस्थिता नमः तस्यै नमो नमः। ओम या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमः तस्यै नमो नमः। ओम या देवी सर्वभूतेषु दयारूपेण संस्थिता नमः तस्यै नमो नमः। तस्यै नमो नमः। ओम या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमः तस्यै नमो नमः। ओम या देवी सर्वभूतेषु हस्तरूपेण संस्थिता नमः तस्यै नमो नमः। ओम या देवी तस्यै नमो नमः।
देवाय किरणम् ओमो देवं सर्वाम् उमस्वरेदं श विशालं श प्रदीपं शरणं तावत्रिं श मनोहरणं श दत्त्वा नत्यानामं पुण्यदेव सर्वकाम् तस्यै नमो नमः ओम या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमः तस्यै नमो नमः ओम या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमः तस्यै नमो नमः ओम या देवी सर्वभूतेषु सत्तारूपेण संस्थिता नमः तस्यै नमो नमः भूतेषु नमः जातिरूपेण संस्थिता नमः तस्यै नमो नमः ओम या देवी सर्वभूतेषु गौम सर्वादेव शान्तिरूपेण संस्थिता नमः तस्यै नमो नमः ओम या देवी सर्वभूतेषु पुष्पमालारूपेण संस्थिता नमः तस्यै नमो नमः ओम या देवी सर्वभूतेषु स्कन्दरूपेण संस्थिता नमः तस्यै नमो नमः ओम या देवी सर्वभूतेषु सत्यानि रूपेण संस्थिता नमः तस्यै नमो नमः ओम या सर्वभूतेश्वर्या पे कालरात्रि रूपेण संस्थिता नमः तस्यै नमो नमः ओम या देवी सर्वभूतेषु शांति रूपेण संस्थिता नमः तस्यै नमो नमः ओम या देवी सर्वभूतेषु शांति रूपेण संस्थिता नमः तस्यै नमो नमः ओम या देवी सर्वभूतेषु जाति रूपेण संस्थिता नमः तस्यै नमो नमः ओम या देवी सर्वभूतेषु लज्जा रूपेण संस्थिता नमः तस्यै नमो नमः ओम या देवी सर्वभूतेषु शांति रूपेण संस्थिता नमः तस्यै नमो नमः ओम या देवी सर्वभूतेषु लक्ष्मी रूपेण संस्थिता नमः तस्यै नमो नमः ओम या देवी नमः तस्यै नमो नमः ओम या देवी सर्वभूतेषु सृष्टि रूपेण संस्थिता नमः तस्यै जाति रूपेण संस्थिता नमः तस्यै नमो नमः ओम या देवी सर्वभूतेषु भान्ति रूपेण संस्थिता नमः तस्यै नमो नमः ओम या देवी सर्वभूतेषु शांति रूपेण संस्थिता नमः तस्यै नमो नमः ओम या देवी सर्वभूतेषु श्रद्धा रूपेण संस्थिता नमः तस्यै नमो नमः ओम या देवी सर्वभूतेषु शांति रूपेण संस्थिता नमः तस्यै नमो नमः ओम या देवी सर्वभूतेषु हस्तलक्ष्मी रूपेण संस्थिता नमः तस्यै नमो नमः ओम या देवी सर्वभूतेषु अनन्या रूपेण संस्थिता नमः तस्यै नमो नमः ओम या देवी सर्वभूतेषु शक्ति रूपेण संस्थिता नमः तस्यै नमो नमः ओम या